नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। वैमान्याः सुरसरस्वती साधकाः व्यासश्री परिवारस्य दायादाः व्यासश्री परिवारस्य सदस्याः महामान्याः विद्वांसः अत्र व्यासश्री परिवारः न केवलम् अस्माकं भारतवर्षे संस्कृतस्य प्रचाराय प्रसाराय कार्यं करोति। भवन्तः जानन्ति विगते भानुवासरे तत्र नेपाल प्रदेशीयानां संस्कृतकवीनां या काव्यकृतिः आसीत् तस्मिन् विषये अपि अस्माकं प्रचेष्टा आसीत्। तत्र न केवलम् अस्माकं भारतवर्षे भारतात् बहिः यत्र संस्कृतस्य चर्चा भवति तत्र संस्कृतकवीनां कीदृशी स्थितिः तेषां काव्यकृतिः का वर्तते अस्मिन् विषये व्यासश्री परिवारपक्षतः तत्र प्रचेष्टा वर्तते। यथा संस्कृतज्ञानम् उन्नतिः भवेत्, यथा अस्माकं गवेषकाः यथा अस्माकं अनुसन्धातारः तत्र उपकृताः भविष्यन्ति, तदर्थम् अस्माकम् इयं प्रचेष्टा वर्तते। भवन्तः जानन्ति अस्य कार्यक्रमस्य प्रच्छन्ने ये स्थित्वा अस्मान् प्रोत्साहयन्ति, येषाम् आशीर्वचनेन अयं कार्यक्रमः प्रचलति, ते भवन्ति अस्माकं समेषां गुरवः आचार्याः प्रातस्मरणीयाः भारतमातुः योग्यपुत्रीषु अन्यतमाः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः बहूनां विश्वविद्यालयानां कुलपतिचराः प्रातस्मरणीयाः आचार्याः हरेकृष्ण सत्पथी महोदयाः ते अत्र कार्यक्रमे सभापतयः भवन्ति इति हेतोः अस्मिन् कार्यक्रमस्य प्रारम्भे तेषां चरणकमलयोः नतिततिः विनिवेदयामि। तेषाम् आज्ञानुसारम् अस्य कार्यक्रमम् अहं प्रारम्भं कर्तुम् इच्छामि। भवन्तः जानन्ति अद्य अस्माकं यः विषयः वर्तते सः विषयः वर्तते आचार्य वीरेन्द्र भट्टाचार्य कृतिषु गवेषणाधारा। अत्र जे आधारपुरुषत्वेन अस्माभिः सह संयोजिताः सन्ति ते भवन्ति अस्माकम् अनुजकल्पाः, अस्माकं समेषां परिचिताः। मिदनापुरे अवस्थितस्य स्वयं शासितमहाविद्यालयस्य इदानीं तु विश्वविद्यालयत्वेन सर्वकारैः उद्घोषितः वर्तते। संस्कृतविभागस्य विभागीयाः प्रमुखाः अस्माकं समेषां परिचिताः गिरिधारी पण्डा महोदयाः। यद्यपि इमे महान्तः वैयाकरणाः भवन्ति तथापि साहित्यशास्त्रे येषां महती रुचिः वर्तते इति हेतुः अस्माकम् आमन्त्रणं स्वीकृत्य इतः पूर्वमपि ते भट्टिकाव्ये गवेषणाधारा अस्मिन् विषयम् आधारीकृत्य अत्र तेषां प्रबन्धम् उपस्थापितवन्तः। अद्य ते अस्माकम् आमन्त्रणं स्वीकृत्य अद्य ते वीरेन्द्र भट्टाचार्य कृतिषु गवेषणाधारा अस्मिन् विषये ते उपस्थापयिष्यन्ति इति हेतुः व्यासश्री परिवारपक्षतः तेषाम् अत्र स्वागतं विदधामि। भवन्तः जानन्ति अस्माकम् अनुजकल्पाः दुर्गाशरणरथ महोदयाः इदानीं शृङ्गवेरीपुरे वसन्ति। ते अस्माकम् आमन्त्रणं स्वीकृत्य सदैव अस्माभिः सह संयोजिताः सन्ति। कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं कार्यक्रमस्य प्रारम्भे मङ्गलाचरणं कुर्वन्ति इति हेतुः तेषामपि अत्र अहं स्वागतं करोमि। पुनश्च अत्र अस्माभिः सह बहवः विद्वांसः विदुष्यः संयोजिताः सन्ति। तत्र गंगाधर मेहर विश्वविद्यालयतः सुनेली देई महोदयाः सन्ति। तत्र गतिकृष्ण पाणिग्राही महोदयाः अस्माभिः सह संयोजिताः सन्ति झारखंड प्रदेशतः। अस्माकं नारायण नम्बोदरी महोदयाः केरलतः संयोजिताः सन्ति। अस्माकं मातृकल्पाः सावित्री सत्पथी महोदयाः संयोजिताः सन्ति। अस्य कार्यक्रमस्य निदेशकाः उमाकान्त पण्डा महोदयाः ये अन्तिमे शान्तिपाठं करिष्यन्ति ते अपि संयोजिताः सन्ति। एतदतिरिक्तं मम बहवः शोधछात्राः अत्र संयोजिताः सन्ति। तेषां समेषां कार्यक्रमस्य प्रारम्भे अहम् अत्र स्वागतं करोमि। भवन्तः जानन्ति अद्य अस्माकं ये समन्वयकाः भवन्ति ते कार्यव्यस्ताः सन्ति। इदानीं ते व्योमयानेन तिरुपतितः आगच्छन्ति इति हेतुः तेषां कार्यम् अहमेव निर्वहयामि। इति हेतुः इदानीम् अहम् अनुरुन्धे दुर्गाशरणरथ महोदयान्
ते कृपया वैदिक मंगलाचरणेन कार्यक्रमं प्रारम्भयन्तु इति। दुर्गाशरणरथ महोदय। श्री गुरुभ्यो नमः। हरि ओम। राजन्तमध्वराणां गोपामृतस्य दीदिवीं वर्धमानगस्वेदमे स नः पितेव सूनवेग्ने सुपायनो वा स च सवानस्वस्तये अग्ने तवन्नो अन्तमा उदतराता शिवो वावरूथ्याः वसुरग्निर्वसुश्रवा अच्छा नक्षद्युमत्तमग्नोर इन्दाः तन्तवा शोचिष्ठति दिवस्वं नायनूनमीमहे सखेभ्यः स नो बोधिशरधिहवमरुष्याणो अघायतः सोमसमातो। हरिः ओम्। धन्यवादाः दुर्गाशरणरथ महोदयः। भवन्तः जानन्ति अस्माकं कार्यक्रमस्य अयमेव नियमः वर्तते। कार्यक्रमस्य प्रारम्भे अस्य कार्यक्रमस्य किं उद्देश्यं किं वैशिष्ट्यं वर्तते अस्मिन् विषये प्रास्ताविकं भाषणम् अस्माकं सभापति महोदयाः उपस्थापयन्ति, अपि च अस्माकं समेषां कृते आशीर्वचनं ते दास्यन्ति। इति हेतोः इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यान् हरेकृष्ण सत्पथि महोदयान् अस्य कार्यक्रमस्य विषये तेषां प्रास्ताविकम् उपस्थापयन्तु, अपि च अस्माकं समेषां कृते तेषाम् आशीर्वादं प्रयच्छन्तु इति। आचार्यः। धन्यवादाः महला महोदयाः, धन्यवादाः दुर्गाशरणरथ महोदयाः। व्यासश्री परिवार पक्षतः आयोजिते अस्मिन् आलोचनाचक्रे ये संयुक्ताः तेभ्यः सर्वेभ्यः विद्वद्भ्यः विदुषीभ्यः ताभ्यः विदुषीभ्यः बहूनि अभिनन्दनानि विज्ञापयामि। अद्य अस्माकं परमं सौभाग्यम् आधारपुरुषरूपेण डॉक्टर गिरिधारी पंडा महोदयाः एव उपस्थिताः। ते मेदिनापुर स्वयं शासित महाविद्यालयस्य संस्कृत विभागे एव अध्यापकाः आचार्याः विद्यन्ते। भवन्तः जानन्ति मेदिनापुर स्वयं शासित महाविद्यालयः एकः महान् महाविद्यालयः भवति। तत्र सर्वकारैः अयं महाविद्यालयः विश्वविद्यालयरूपेण उन्नीतः इति महान् आनन्दस्य विषयः। तस्मिन् विश्वविद्यालये एव कार्यं कुर्वन्ति अस्माकं ये आधारपुरुषाः डॉक्टर गिरिधारी पंडा महोदयाः। व्यासश्री परिवार पक्षतः यत् एतत् आयोजनं क्रियते तस्य आयोजनस्य मुख्यं लक्ष्यं भवति यत् समग्र विश्वे वयं प्रतिपादयितुं कामाः भवामः यत् संस्कृतभाषा एका अमृतभाषा भवति। संस्कृतभाषायाः कदाचित् मृत्यु वा अवक्षयः कदाचित् स्यात्, किन्तु मृत्युर्न भवति। इयं भाषा अतीव प्राचीन भाषा भारतवर्षस्य आत्मस्वरूपिणी इयं भाषा बहुभ्यः कालेभ्यः एव प्रचलिता आसीत्। वेदानां तु रचनाकालः कोऽपि निर्धारयितुं न शक्नोति। रचनाकालं वयं निर्धारयितुं न शक्नुमः। तथापि यदा सृष्टेः प्रारम्भः सञ्जातः ततः आरभ्य ब्रह्मणः मुखनिःसृता वाणी एव वेदरूपेण परिचिता, किन्तु बहुकालं यावत् इयं श्रुतिरूपेण एव अस्माकं समक्षम् आसीत्। वेदव्यासेन कृष्णद्वैपायन वेदव्यासेन सर्वप्रथमतया प्रायशः 5,000 वर्षेभ्यः प्रागेव वेदानां संकलनं तैः कृतम्। अतः व्यासः वेदव्यासरूपेण एव परिचितः। कथनस्य एतत् आभिमुख्यं सहस्र वर्षेभ्यः प्राक् या भाषा अस्मिन् भारतवर्षे वा विश्वे प्रचलिता आसीत्, तस्यां भाषायां न केवलं वैदिककाले, न केवलम् उपनिषत्काले, न वा रामायण महाभारतकाले, न वा कालिदासस्य काले, न वा जयदेवस्य काले, न वा विश्वनाथ कविराजस्य काले, अथवा पंडितराज जगन्नाथस्य काले
एव तस्यां भाषायां ग्रन्थाः विरचिताः। अपि तु आधुनिककाले स्वाधीनोत्तरकाले अपि स्वाधीनतायाः प्राक् अपि यदा ब्रिटिश राजत्वम् आसीत् तस्मिन् समये अपि इयं भाषा, यद्यपि अस्या भाषायाः उपरि अत्याचारः कृतः तथापि इयं भाषा न मृता। अस्यां भाषायां रचनाः प्रचलन्ति, अद्यापि प्रचलन्ति। व्यासश्री परिवारस्य वा अस्माकं गवेषणा प्रतिष्ठानस्य इदमेव लक्ष्यं भवति यत् न केवलं प्राचीनकाले ये ग्रन्थाः विरचिताः, यानि काव्यानि विरचितानि, तेषां काव्यानाम् उपरि अनुशीलनं वा अनुसन्धानं वा आलोचनम् अस्माभिः कर्तव्यम्, अपि तु आधुनिककाले अपि। अतः सम्प्रति आधुनिककाले यानि काव्यानि विरच्यन्ते, या कृतयः कवीनां रचनाकाराणाम् अपि अवलोक्यन्ते, तासु कृतिषु कथं गवेषणाधारा प्रचलिता अस्ति, कथं प्रचलिता भविष्यति, अनुसन्धानस्य दिशायाः परिवर्तनम् आवश्यकं न वा, प्रासंगिकताम् आधारीकृत्य साम्प्रतिक समाजस्य प्रासंगिकताम् आधारीकृत्य अस्माभिः गवेषणायाः धारायाः तत्र परिवर्तनम् अस्माभिः कर्तव्यं न वा, एतत् सर्वमेव अस्माभिः सम्प्रति करणीयमेव। अतः व्यासश्री परिवार पक्षतः साम्प्रतिक युगे यानि काव्यानि अपि विरचितानि सन्ति, तेषु गवेषणाधारा कथं प्रचलति तद्विषये एव अस्माभिः सम्प्रति आलोचनं क्रियते। अद्य अस्माकं परमं सौभाग्यम् आचार्य वीरेन्द्र कुमार भट्टाचार्य महोदयानां कृतिषु गवेषणाधारा इति विषयम् आधारीकृत्य अस्माकं ये आधारपुरुषाः स्वकीयं वक्तव्यम् उपस्थापयन्ति ते भवन्ति गिरिधारी पंडा महोदयाः, डॉक्टर गिरिधारी पंडा महोदयाः। ते वैयाकरणाः, साहित्यिकाः अपि, ते अनुसन्धातारः, गवेषकाः सन्ति, निष्णाताः। गवेषणायां तेषां नैपुण्यं विद्यते। अतः तेभ्यः महोदयेभ्यः अहं व्यासश्री परिवार पक्षतः मम शुभेच्छाः शुभकामनाः विनिवेदयामि। अस्य विषयस्य आलोचना द्वारा न केवलं वीरेन्द्र भट्टाचार्य महोदयानां कृतिषु गवेषणाधारायाः आलोचनम् अस्माभिः क्रियते, अपि तु संस्कृत भाषा, अमृत भाषा, अक्षर भाषा, अक्षय भाषा, यावत् गंगा च गोदा च यावत् विंध्य हिमाचलो यावत् भारतवर्षं स्यात् तावदेव हि संस्कृतं सहस्रवर्षेभ्यः प्राक् अनया भाषया एव काव्यानि विरच्यन्ते, शास्त्राणि अपि लिख्यन्ते। न एतादृशी न कापि भाषा विद्यते विश्वस्मिन् अपि विश्वे, यस्यां यां भाषाम् आधारीकृत्य लेखकाः रचयितारः वर्षाणि सहस्र वर्षाणि यावत् काव्यानि वा शास्त्राणि लिखन्ति। एतत् अस्माकं परमं गौरवम्। स एव गवेषणायाः अस्माकं मूलाधारः भवति। अतः भवतु पुनरेकवारं गिरिधारी पंडा महोदयेभ्यः अभिनन्दनं विनिवेदयामि। तथा च ये अत्र संयुक्ताः सन्ति ते तु अस्माकं अस्माकमेव शुभचिन्तकाः, न केवलं शुभचिन्तकाः, परिवारस्य एव अस्माकं परामर्शदातारः, ते उपदेष्टारः, ते अस्माकं सदस्याः, ते ज्येष्ठाः सदस्याः, कनिष्ठाः सदस्याः। अस्माकं परिवारः एकः एव परिवारः, सः व्यासश्री परिवारः, सः संस्कृत परिवारः। सम्प्रति G20 सम्मेलन मध्ये अस्माभिः उक्तं यत् one earth, one family and one future। तद् वयम् एवमेव उपस्थापयितुम् इच्छामः। one earth, एकमेव विश्वम्, तत्र one एव भवति, one family, एकः एव परिवारः। सः परिवारः संस्कृत परिवारः, सः परिवारः संस्कार संपन्नः परिवारः, सः परिवारः विश्वस्य परिवारः। and one future, फ्यूचर नाम
अस्माकं भविष्यकालः समुज्ज्वलः भवेत्। कथं समुज्ज्वलः भविष्यति? यदि अस्माकम् अन्तःकरणं पवित्रं न स्यात्, वयं सर्वे संस्कार संपन्नाः न भविष्यामः, संस्कृत भाषा यदि जीविता न भविष्यति, तर्हि अस्माकं भविष्यकालः अपि उज्ज्वलः वा मङ्गलमयः नैव भविष्यति। अतः आगच्छन्तु। वन अर्थ इयमेव पृथिवी संस्कृतस्य पृथिवी, वन फैमिली अयमेव परिवारः संस्कृतस्य एव परिवारः, एंड वन फ्यूचर संस्कृत भाषायाः संरक्षणम्। आधुनिक युगे यथा संस्कृतेन काव्यानि लिख्यन्ते, शास्त्राणि विरच्यन्ते, तथा आगामिनि काले अपि अस्माकं ये अद्य कनिष्ठाः अनुसन्धातारः विद्यार्थिनः योगदानं कुर्वन्ति, ते अपि रचनायां प्रवृत्ताः भवन्तु इति प्रेरणां प्रदातुं व्यासश्री परिवार पक्षतः अयमेव अभिनव प्रयासः अस्माभिः क्रियते। भगवतः जगन्नाथस्य आशीर्वादेन, विश्वनाथस्य आशीर्वादेन, वेंकटनाथस्य आशीर्वादेन, महाकाल्याः आशीर्वादेन अयं प्रयासः अवश्यं साफल्यमण्डितः सञ्जातः पुनरपि भविष्यति। अस्य कार्यक्रमस्य यः प्रभावः सर्वेषाम् उपरि पतिष्यति, स प्रभावः रचनात्मकः प्रभावः, सकारात्मकः प्रभावः। तेन प्रभावेन पुनश्च विश्वम् उद्भासितं भविष्यति, ज्ञानालोकेन उद्भासितं भविष्यति। यथा एकदा व्यासः भारतवर्षस्य ज्ञानमय प्रदीपमेव प्रज्वाल्य समग्र विश्वं प्रज्वालितवान्, आलोकेन समुद्भासितवान्, ज्ञानस्य आलोकेन समुद्भासितवान्, तथैव व्यासश्री पक्षतः एवं भूतेन आयोजनेन एकः समयः आगमिष्यति, यस्मिन् समये समग्रं विश्वं ज्ञानस्य आलोकेन उद्भासितं भविष्यति। तस्मिन्नेव समये भारतवर्षं विश्वगुरुरूपेण एव विवेचितं भविष्यति इति उक्त्वा पुनरेकवारं सर्वेभ्यः मम शुभकामनाः, कनिष्ठेभ्यः मम शुभाशीर्वादं विनिवेद्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतम्। वयं तु धन्याः कृतकृत्याः आचार्याः, यथा भवन्तः उक्तवन्तः संस्कृतभाषा न कदापि मृता आसीत् न कदापि भविष्यति। यावत् स्थास्यन्ति गिरय सरितश्च महीतले तावत् इयं संस्कृतभाषा लोकेषु प्रचरिष्यति। तत्र अंग्रेज शासनकालतः कालिदासस्य समये पुनश्च कालिदासात् पूर्वमपि ये तावत् राजानः भारतवर्षं शासनं कृतवन्तः, तेषां शासनसमये कथं संस्कृतस्य भाषायाः स्थितिः आसीत्, परवर्ती समये आधुनिके युगे कथं संस्कृतस्य स्थितिः वर्तते, एतत् सर्वं ज्ञापयितुं छात्राणां समक्षे आनयितुम् अस्माकम् इयं प्रचेष्टा प्रचलति ज्ञान व्यासश्री परिवार पक्षतः। न केवलम् अस्माकं तत्र वीरेन्द्र भट्टाचार्य कृतिषु गवेषणाधारा अस्मिन् विषये अस्माकं लक्ष्यं वर्तते, परन्तु इतः पूर्वं ये सर्वे कवयः आसन् कथं संस्कृतस्य स्थितिः आसीत् अस्मिन् विषये अपि अस्माकं लक्ष्यं छात्राः जानीयुः कथं संस्कृतस्य स्थितिः आसीत्। अतः भवताम् आशीर्वादेन अयं कार्यक्रमः प्रचलति इति हेतोः व्यासश्री परिवार पक्षतः भवतां चरणकमलयोः नतिततिः प्रणतिततिः विनिवेदयामि। तर्हि भवन्तः ज्ञातवन्तः अस्माकं ये समन्वयकाः भवन्ति ते प्रसिद्धाः आलङ्कारिकाः सन्ति, अपि च छात्राणां कृते दत्तप्राणाः सन्ति। यद्यपि इदानीम् अद्यते अनुपस्थिताः, परन्तु अस्य कार्यक्रमस्य बाधः वा ज्ञानगङ्गायाः यथा प्रवाहस्य ज्ञानप्रवाहस्य यथा बाधः न स्यात् तदर्थम् अस्माकं कृते सुव्यवस्थां कृत्वा ते अद्य गतवन्तः, इदानीं ते आगच्छन्ति। अस्तु, तर्हि अद्य अस्माकं ये आधारपुरुषाः सन्ति अस्माकं समेषां परिचिताः इमे भवन्ति। श्री जगन्नाथ संस्कृत विश्वविद्यालयात् उत्तीर्णाः व्याकरण विभागात् लब्धस्वर्णपदकाः भवन्ति आचार्याः डॉक्टर गिरिधारी पण्डा महोदयाः। इतः पूर्वं मया उक्तं यद्यपि एते वैयाकरणाः भवन्ति तथापि साहित्ये येषां महती रुचि वर्तते। इदानीं ते मेदिनीपुर स्वयंशासित महाविद्यालयस्य सर्वकारैः अयं महाविद्यालयः विश्वविद्यालयत्वेन उद्घोषितः अस्ति। इदानीं तत्र इमे कार्यं कुर्वन्ति। छात्राणां
मार्गदर्शकरूपेण कार्यं कुर्वन्ति। अस्माकम् आमन्त्रणं स्वीकृत्य अद्य अत्र ते उपस्थापयिष्यन्ति वीरेन्द्रभट्टाचार्यकृतिषु गवेषणाधाराः। तर्हि आगच्छन्तु, अस्माकम् आधारपुरुषाः अनुरुध्यन्ते, ते तेषां विषयम् उपस्थापयन्तु इति। गिरिधारी पण्डा महोदय। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अत्र समुपस्थिताः अस्माकं गुरुवर्याः आचार्याः सर्वेषाम् आचार्याः प्रातस्मरणीयाः विविध गुणेषु विभूषिताः विश्वस्मिन् विश्वे सुप्रतिष्ठिताः आचार्याः हरे कृष्ण शतपथी महोदयाः येषाम् आशीर्वचनेन न केवलं व्यासश्री परिवारस्य अपितु विश्वस्मिन् विश्वे सर्वेषाम् एव येषाम् आशीर्वचनेन अस्माकं हृत्कानने चित् प्रसूनं प्रसूत गुरुवर्यैः महोदयैः उक्तं यत् संस्कृत भाषा चर्चायां संस्कृतस्य समुन्नत्यर्थं च संस्कृतस्य विकासार्थं बहवः आचार्याः विशेषतः अर्वाचीन समकालीन संस्कृत साहित्ये बहवः आचार्याः एव तेषां नाम स्वर्णाक्षरेण लिपिबद्धं कुर्वन्ति कृतवन्तः, अधुनापि कुर्वन्ति। वयं जानीमः संस्कृतस्य उन्नत्यर्थं यथा भारतवर्षे बहवः श्रेष्ठाः कवयः, काव्यकाराः, नाट्यकाराः, प्राबन्धिकाः तेषां कृति माध्यमेन संस्कृतस्य समुन्नतिः तैः साधिता। तथैव अस्माकं बंगभूमौ अपि संस्कृत भाषा चर्चायां साहित्य चर्चायां च बंगभूमौ बंगीयाः आचार्याः अप्रतिम मतिसम्पन्नाः आसन्, अधुनापि सन्ति। विशेषतः दशम शताब्द्याः परं मध्ययुगे संस्कृते काव्य, नाटक, अलंकार शास्त्र, छंद शास्त्र, कोश, गणित, व्याकरण, संगीत विद्या, काम शास्त्र, आयुर्वेद इत्यादिषु न्यायशास्त्र, वेदांत, स्मृत्यादिषु शास्त्रेषु वंगीय विद्वद्वराः बहून् ग्रन्थान् विनिर्माय ख्रीष्टीय दशम शतके मुख्यतः मध्ययुगं यावत् बंगभूमौ एषा सुनिर्दिष्टा नासीत्, परन्तु परस्मिन् समये मध्ययुगात् परं बंगभूमौ तादृशी संस्कृत भाषा चर्चायां वंगीय परंपरायाः तत्र नव्यनाय नदिया इति भूमेः योगदानम् एवं प्रकारेण ईश्वरचन्द्र विद्यासागरः मनसि आयाति नारायणदासस्य कांस्कान् वदामः बंगभूमौ ये खलु आचार्याः सन्ति तेषां योगदानं बंगभूमौ संस्कृत साहित्य विकास साधन भारत भूमौ पराधीन बंगभूमौ येषाम् अवदानम् आसीत् तथैव स्वाधीन बंगभूमौ अपि तेषां कृतीन् विधाय निर्माय च संस्कृत भाषायाः समुन्नतिं साधितवन्तः। अन्यतमः तदनन्तरं बहवः सन्ति एव सिद्धेश्वर चट्टोपाध्यायः, चक्रधर आचार्याः, नित्यानंद मुखोपाध्यायः, सुखमय मुखर्जी, दीननाथ त्रिपाठी एवं भावेन बहवः बंगीयाः कवयः लेखकाः सम्यक् न श्रूयते। भ्राता सम्यक् न श्रूयते।
गिरिधारी अधुना ଶୁଣା श्रूयते ଯାଉନି वा? ଠିକ ଠାକ ତମର। ହଁ अधुना श्रूयते। अधुना तले मध्ये मध्ये समस्या भवति चिन्तयामि। भवतु नाम वीरेन्द्र कुमार भट्टाचार्यः देशस्य भारतीय प्रशासन सेवायां नियुक्तः PRS कलिकता विश्वविद्यालयस्य डिलीट इति उपाधिना विभूषितः आसीत्। देशस्य विविध प्रशासनिक पदे सेवारतां देशमातृकां सेवितवान्। तेन सह आधुनिक संस्कृत साहित्ये अस्य रुचिः आसीत्। वयं जानीमः एते मोह आसीत् एवं तस्मिन् एव समये विविध दार्शनिक वैदेशिक छन्द गीत राग न केवलं तस्मिन् समये अधुना अधुना गवेषणाधारा इत्युक्ते तत्र प्रचलिताः बहवः अर्थाः निरूप्यन्ते। अहं तस्मिन् विषये न आलोचयामि। धारा नाम किं यदस्तु वीरेन्द्र भट्टाचार्येण जानी बाजे गिरिधारी गिरिधारी किमपि न श्रूयते। न श्रूयते। अन्यत्र एकनिमेषं मध्ये। हाँ हाँ आगच्छतु। अधुना श्रूयते? श्रूयते श्रूयते अधुना वदतु। अत्र मुख्यतः सानेट संग्रह कलापिका इति नाम्ना भाइना ओल्लै सारिलेଣି कि? मोहिनी धर्मानंद सर नमस्कार। हाँ हाँ चालू किन्तु गिरिधारी कथा शुणा जाउनि। न न श्रूयते गिरिधारी किमपि न श्रूयते। किं करणीयम्? नमस्कार। अधुना श्रूयते वा? अधुना श्रूयते वदतु। परन्तु हाँ मध्ये श्रूयते श्रूयते। मध्ये न श्रूयते। एकनिमेष स्थानान्तरणं करोमि। उच्यतां श्रूयते श्रूयते।
श्रूयते वा? श्रूयते श्रूयते। श्रूयते। धन्यवाद। तेन प्रकाशितानि नाटकानि सिद्धार्थचरितं शार्दूलशकटं शरणार्थीसंवादः पुनः एकं सहसनं विद्यते वेष्टनव्यायोगः गीतिनाट्यं श्रीगीतगौराङ्ग एतत् व्यतिरिच्य तत्र बहवः अनेकाः अप्रकाशितकृतयः सन्ति यथा लक्षणव्यायोगः मेघदौत्यं मार्जिनाचातुर्यं चार्वाकताण्डवं सुप्रभा स्वयंवरः एवं प्रकारेण तेन माने एते ग्रन्थाः अप्रकाशिताः अधुनापि। तत्र मुख्यतः प्रथमतया तेन सानेट् संग्रह कोलापिका इति नाम्ना तत्र प्रतिपादितः। वयं जानीमः शेक्सपियर जो सोनेट शब्द शेक्सपियर पुनः सोनेट शब्द पैतृक तेन कोलापिका के ग्रन्थे विश्व संस्कृत साहित्ये विशेषतः आधुनिक संस्कृत साहित्ये मुख्यतया प्रथमतया संस्कृत साहित्ये कोलापिका माध्यमेन सोनेट्स तेन विरचितः। अस्य रचना संसारे यद्यपि नाटकानि बाहुल्येन सन्ति तथापि सर्वत्र अस्य कवित्वं प्रमाणितम् एव। एतस्य सानेट् संग्रहः यद्यपि शेक्सपियर मधुसूदन दत्त मधुसूदन दत्त एवं प्रकारेण तत्र पित्राक् शेक्सपियर इति द्वाभ्यां सुप्रतिष्ठाभ्यां सोनेट् परंपरां स्वीकृत्य अयं कविः प्रथमतया दृढ़ विश्वासेन सामर्थ्येन च सह तां शैलीं संस्कृत साहित्ये आधुनिक संस्कृत साहित्ये प्रतिष्ठापयति। अयं तु गर्वस्य विषयः। संस्कृत साहित्ये प्रथमतया पूर्ण रूपेण वीरेंद्र कुमार भट्टाचार्य महोदयेन सानेट संग्रह आफ्टर द शेक्सपियर एंड पित्राक he is the first person of the Sanskrit प्रथमतया तेन सोनेट संग्रह समुपस्थापितः। तत्र 14 लाइन्स 14 वाक्यानि 14 पद्यानि विद्यन्ते एवं प्रकारेण यः नियमः मुख्यतः शेक्सपियर इत्यस्य शैलीं पित्राक इत्यस्य शैलीद्वयं स्वीकृत्य तस्य सोनेट संग्रहः प्रतिष्ठापितः। सोनेट इत्यस्य कृते कविना कोलापिका संस्तवकम् इति नामद्वयं स्वीकृतम् अस्ति। किरातार्जुनीये भारविना चतुश्लोकात्मकं वयं जानीमः काव्यं कोलापकं प्रयुक्तम्। अत्र भट्टाचार्य महोदयः 14 पदी कवितां कोलापिकाम् इति अभिदधाति। यं विधा माइकेल मधुसूदन दत्त वंगीय साहित्ये उपन्यस्ता रवीन्द्रनाथेन अपि परिबृंहिता। अन्येपि बहवः आधुनिकाः कवयः पारंपरिक छन्दोभिः मुक्त छन्दोभिश्च स्वैरं सोनेट प्रणयन्ति। संस्कृत साहित्ये सोनेट इत्यस्य प्रयोगः आसीत् परन्तु पूर्णतया नासीत्। यथा आचार्य रामकिशोर मिश्रः पंचपदितः दीर्घतरम् अपि छन्दसं भेदोपभेदैः लक्षयति यथा मया उक्तम्। परन्तु संस्कृत साहित्ये पूर्णतया सानेट लक्षण लक्षितस्य सानेट प्रणयनस्य प्रथम श्रेयः गच्छति श्री वीरेंद्र भट्टाचार्याय एव।
तत्र मांगलिकीं विहाय 50 अस्माकं साहित्य बंग भूमौ प्रतिष्ठिता साहित्य परिषद पत्रिका विद्यते तत्र प्रकाशिता आसन् पुनश्च तत्र 14 पादाः सन्ति एव पित्राक शैल्या अष्टकं षट्कम् इति भागद्वयं विद्यते यथा कख खक कख खक गघंग गघंग पश्यन्तु अत्र शैलीं भवति अष्टक षट्क कख खक इति अष्टक वर्गाः सन्ति पुनश्च गघंग गघंग इति षट् वर्गाः सन्ति इयं शैली भवति पित्राक शैली पुनश्च तत्र शेक्सपियर शैली भवति कख गघ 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 गच गच तत्र 1 2 3 4 5 द्वादश शैल्या सन्ति एकां मांगलिकीं विहाय इह लसन्ति तत्र विशेषतः 50 संस्तवकाः सन्ति तले शेक्सपियर शैली अनुप्राणितः तस्य एव भावभाविताः पुनश्चित् पित्राक् शैलीम् अनुप्राणितः तस्य एव भावभाविकाः सन्ति अतः यदा वयं गवेषणां कुर्मः विशेषतः सनेट् परम्परायां संस्कृत साहित्ये तत्र कंपैरेटिव स्टडी ऑफ सोनेट्स ऑफ वीरेंद्र कुमार भट्टाचार्य एंड शेक्सपियर इति भवितुम् अर्हति तुलनात्मकम् अध्ययनं पुनश्च कंपैरेटिव सोनेट्स ऑफ द वीरेंद्र भट्टाचार्य एंड पित्राक् इति अपि भवितुं भवति पुनश्च कंपैरेटिव स्टडी ऑफ सोनेट्स ऑफ वीरेंद्र भट्टाचार्य एंड अदर पोएट्स ऑफ अधुनातन युगे खलु कवयः सन्ति यथा अन्यासु भाषासु रवीन्द्रनाथ भट्टाचार्य रवीन्द्रनाथ मधुसूदन दत्त माइकेल मधुसूदन दत्त महोदय सोनेट इति पद्यैः सह तत्र तुलनात्मकम् अध्ययनं वयमपि कर्तुम् अस्माभिः अपि कर्तुं शक्यते पुनश्च यथा अस्माकं गवेषणा रीति अस्ति तत्र क्रिटिकल स्टडी ऑफ सोनेट्स ऑफ वीरेंद्र कुमार भट्टाचार्य एवं प्रकारेण तत्र रिसर्च नीत्वा एव तत्र गवेषणा प्रविधि माध्यमेन अत्र सोनेट मध्ये वीरेंद्र भट्टाचार्य विरचितस्य सोनेट संस्तवकानां मध्ये अपि तत्र गवेषणा धारा प्रचलिष्यति अधुना यावत् मन्ये एतस्मिन् विशेषतः वीरेंद्र कुमार भट्टाचार्यस्य विषये न कापि गवेषणा धारा विशेषतया समुपलब्धा यद्यपि कुत्रचित् भवति एव भवति एव प्रचलति एव परन्तु अधुना यावत् मुख्यतया वा बहुलतया विषयेऽस्मिन् गवेषणाः न प्रचलिताः मन्ये पुनश्च अत्र एतेषु संस्तवकेषु शेक्सपियर शैली अनुप्राणितेषु तेषां काचित् लक्ष्यते परिलक्ष्यते भावभाविताः क्वचित् वङ्गीय काव्य अनुवाद रूपाः वङ्गीय शैली अपि तैः तत्र अनुप्रणीता पुनश्च कुत्रचित् संस्कृत छन्दोविधाः क्वचित् कविर् निर्मित नूतन छन्दोभिः आबद्धाः सततं कोमल भाव दीपिकाः सुर सरस्वत्याः सौन्दर्य संस्तवकाः अत्र कुत्रचित् हास्याश्रु चरितं चित्रगीतिमाल्यं कुत्रचित् च सौन्दर्य पूजा रूपेण तत्र कवि अयं कलयति तथा एकमेव उदाहरणम् अत्र उपस्थापयामि उक्तं च तत्र सोनेट काव्य संग्रह मध्ये मांगलिकी पदे काव्यं हि धर्मो मम न द्वितीयः कालं च काव्यैः कलयाम्यतन्द्रं छन्दो विचित्रं ततश्रीर्लक्ष्मीः कलायाः खलु दैवतका इति निवेदनं तैः साधितं पुनश्च उच्यते तत्र सौन्दर्य पूजा दिश्यते तु येन प्रेमा स हि मृत्युञ्जयः एवं प्रकारेण अनेक कविता मध्ये कलापिका इति भावेन 1969 ख्रीष्टाब्दे तैः कलापिका विरचिता आंग्ल सोनेट शैल्याम् अपि पारंपरिक तत्र किञ्चित् वैशिष्ट्यं तेन प्रदर्शितं
पारम्य गतिशील चल चञ्चल संसारे अपि भावाः तत्र उद्वेलिताः इति स्वकीयं मनोभावं तत्र प्रतिपादयति। वैराग्यस्य चरमशिखरे तत्र प्रथम श्लोके एव साङ्गरूपकस्य छटा विमोहगति यथा उक्तं तेन रात्रि तम पुष्पम समम कामनायाः एवं प्रकारेण तत्र अस्माकं गदा पारंपरिक पंडितानां शैली अपि प्रतिपादिता। कुत्रचित् यथा वयं जानीमः तत्र सनेट् मध्ये आधुनिक विषयाः सन्निवेशिताः यथा निरुपमायाः प्रियायाः औपम्ये शतमुखः सञ्जातः तत्र कवि लोचन कदापि सम्पाशुपमे एवं प्रकारेण तत्र कुत्रचित् परकीया प्रीतिः अपि समुपस्थापिता। परकीयायाः सीमन्त प्रभया विषमूर्छितम् इव इयं धन्वी भूपत्व अपेक्षया द्वैतत्वं निजीकृत्य मुक्तये प्रार्थनां करोति पुष्पधन्वानाः प्रेम्णं कल्पद्रुम स्वरूपिणम्। उक्तं च तेन सीमंत मूले बाल सूर्य वर्चो विभाति भर्त्रासु तोषम बाणैः निषेधो निघृण निषादो भिन्नति मे मम अर्कोशम। एवं प्रकारेण तत्र सनेट् मध्ये संस्तवकेषु विविध भावा विलसन्ति इति सत्यं सर्वमपि कविः कवयति तत्र गभीर समर्पण भावनया कल्पनायाः स्वप्न लोके विहरन् अपि सः रुक्षं वास्तवं प्रत्यक्षीकरोति। अत्र समीक्षा रूपेण अतः अस्य नाटकेषु काव्येषु यथार्थवादं प्रत्यक्षीकरोति प्रोफेसर राधावल्लभ त्रिपाठी महोदय। तत्र उन्होंने वहां पर लिखा है अपने नाटकों की ही तरह भट्टाचार्य का रुझान काव्य में भी यथार्थवाद की ओर है। लोक में क्यों खोया हुआ है एवं प्रकारेण राधावल्लभ त्रिपाठी महोदयेन तदीयं चिन्तनं तत्र उपस्थापितम् एवं भावेन तत्र प्रोफेसर playwrights who live and work in an age which is not only modern, scientific, but full of technologies, are well disposed to make experiments and to introduce such समीक्षकाः एतस्मिन् विषये एतेषां काव्यस्य गुणागुण विषये स्वकीयं मतं प्रकाशयन्ति। पुनः तत्र तैः विरचितं नाटकं भवति प्रथमतः कवि कालिदासं 1969 ख्रीष्टाब्दे कवि कालिदासम् इति नाटकं तैः अस्मिन् नाटके नाटकस्य नामकरणं पुनश्च तथ्यानि तत्र विशेषतया आधुनिक विषयम् उरूरीकृत्य कवि कालिदास नाम्ना प्रचलिताः प्रसिद्ध दन्तकथा निरस्तीकृत्य विशेषतः तस्य रचनानाम् आधारेण प्रस्तुतम् इदं सप्ताङ्कं नाटकं किञ्चित् भिन्न शैल्या रचितं। सप्तरत्नभूषितं विक्रमादित्यस्य राजसभां प्राप्य स्वप्रतिभाबलेन
अष्टम रत्न रूपेण वररुचिः नवम रत्न रूपेण कालिदासस्य नियुक्तौ। कालिदासस्य श्लोकेन नितरं समुल्लसिता राजकन्या तदारभ्य तस्मिन् प्रीणाति स्म। उभयोः प्रीतिः सधीरं संवर्धिता, हृदये मिलिते गोपनं मिलनम् अपि संजातम्। अतः राजकन्या पितुः आयोज्यमाने स्वयंवरे सहमता न जाता, परन्तु ततः परं सर्वं ज्ञात्वा राजा कन्यां प्रासादे बन्दीकृत्य एकवर्षं यावत् कालिदासं रामगिरौ निर्वासयति। दीर्घ विरहात्मक प्रवासात् प्रत्यावर्तनात् परं तयोः विवाहं स्वीकरोति राजा। प्रवास काले राज्ञः तत्पुत्रपुत्रादीनां नाम्ना सुन्दर काव्यानि लिखितानि कालिदासेन इति ज्ञात्वा राजा सन्तुष्टो भवति। नाटकम् अपि सुखान्तं भवति। कुमार संभवम महाकाव्ये मत्पुत्रस्य कुमारस्य उल्लेखः, मेघदूते च पुत्रस्य स्थान प्राप्ति एवं प्रकारेण काव्य कौशलेन जदा अत्र महाकविना अत्र नाट्यकारेण आधुनिक विषयं संश्लिष्य अपि तले महाकवि कालिदासम् इति नाम्ना तत् नाटकम् कृतयः सन्ति। तत्र वीरेन्द्र भट्टाचार्य कृतिषु अलंकार विमर्शः, छन्दो विमर्शः, वीरेन्द्र भट्टाचार्य कृतिषु मनोवैज्ञानिकम् अध्ययनं पुनश्च क्रिएशन शब्द वीरेन्द्र भट्टाचार्य एवं तत्र कविका एवं प्रकारेण गवेषणाः अत्र भवितुम् अर्हन्ति। पुनः 1969 ख्रीष्टाब्देपि शार्दूलशकटं नाम नाटकं तत्र तेन रचितम्। समकालिकं विषयम् अधिकृत्य अहं मन्ये शार्दूलशकटम् इति नाटकं UGC सिलेबस् मध्ये तत्र समुपस्थापितं विद्यते। शार्दूलशकटम् इति नाटकं पुनः तत्र किं कथयामि, तत्र तितिस्सु दुस्तरं मया दुड्डुपेनास्मि सागरम् इति धिया मयापि काचित् तत्र चेष्टा विहिता। शार्दूलशकटम् इति पुस्तकं नासीत्, तत्र सम्पादनं मया साधितम्। चेष्टा विहिता यद्भवतु शार्दूलशकटम् इति विषयः समकालिक विषयम् अधिकृत्य तत्र अत्र नाट्यकारेण समुपपादितः। अस्मिन् नाटके पञ्चाङ्कं नाटकमिदं। प्रायतः अत्र किं भवति, अवहेलितानां साधारणजनानां तथा पश्चिमबङ्गस्य राज्य परिवहन संस्थायाः कर्मचारिणां समस्या आधारितं विद्यते इदं नाटकम्। अस्य नाटकस्य मुख्य विषयः वयं जानीमः। अत्र सर्वकारीय संस्था विद्यते, राज्य परिवहन संस्था, स्टेट बस इति प्रचलति जानम्। तत्र कविकल्पितं कथावस्तुम् अतिरिच्य प्रकरणस्य अन्यं किमपि प्रकरण लक्षणं न अन्वति। प्रकरणम् इदम् इति उच्यते। प्रकरणस्य लक्षणानुसारेण अनेन नाटकेन नाट्यकारः प्रमाणयितुम् इच्छति यत् निर्देशकात् कर्मचारिणां यावत् परस्पर सहयोगेन कापि संस्था कोऽपि विभागः वा सम्यक् चलति। नायकः भवति आदिसुरः, संस्थायाः नायकः आदिसुरः संस्थायाः कर्मचारिणां च मङ्गलं कामयते। कोमलः सरलः शान्तोऽपि स आवश्यकानुसारेण कदाचित् कठोरः भवति। सुचिरं कार्यवितरतौ स्थितायाम् अपि तत्र न क्षन्तव्य। एवं प्रकारेण नाटकस्य विषयः तत्र
दृष्टः महाकवि भट्टेः प्रभावः तस्य नाटके पुनश्च यथा उक्तं तत्र किं भारवेः अर्थगौरवम् विंशः प्रेमिकास्तथा स्निग्धति परंतु वित्तहीनेषु जह ज्ञानी धनहीनेषु जह ज्ञानी स्निह्यति कालकाण्डस्य श्लोकं मनसि आयाति सुलभः पुरुषः राजन् सततं प्रियवादिनः अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः वयं जानीमः तम् आधारीकृत्य मन्ये स्थापितः तथैव महाकवि भट्टेः न तज्जलं जत् सुचारु पंकजम् एवं प्रकारेण यः श्लोकः तथैव तेनैव प्रकारेण तत्र अष्टम श्लोके अपि नसा परा विद्या जया नदीयते ज्ञानम् न तत् भवेत् ज्ञानम् न जेन दीप्यते चित्तम् न चित्त भारम्या ददातु वर्तते स्नेहं विना न तो शक्ति जुक्ता सा। तो वीरेंद्र कुमार भट्टाचार्य न भवेत् जेन चित्तम न दीप्यते यदा चित्त भावर्तिका क्षीणा वर्तते तदा सा न रम्या तथैव स्नेहं विना जुता भवति एवं प्रकारेण तेषां अत्र नाटकीयं वा काव्य वैशिष्ट्यं विद्यते। वीरेन्द्र भट्टाचार्येण तत्र शार्दूलशकटम् इति नाटक मध्ये तैः अत्र प्रतिपादितम् एवं विशेषतः किं जे खलु जनाः तत्र कर्मचारिणः सन्ति दुःखेन कालातिपातं कुर्वन्ति तेषां कृते आन्दोलनं कृत्वा तेषां दुःखं दूरीकर्तुं ते तत्पराः सन्ति। संदर्भे चट्टोपाध्याय वदति thus SS is the non-parallel our author being well aware of the ins and outs of the hearts of his readers as the superb executor of the modern Sanskrit dramas. Modern in true sense, based on ultra-modern topic, not very common in the whole range of the modern Sanskrit literature. एवं प्रकारेण तत्र त्रिपाठी महोदयाः अपि स्वकीयं मतं परिपोषयन्ति। अरुणरञ्जन मिश्र महोदयाः अपि स्वकीयं मतं समीक्षात्मकेन मार्गेण प्रतिपादयन्ति। नारायणदास महोदयाः पुनः प्रोफेसर बनमाली विश्वाल महोदयाः अपि स्वकीयं मतं स्वसमीक्षात्मकेन मार्गेण अस्मिन् एतेषु विषयेषु तत्र कृतिषु विशेषतः शार्दूलशकटम् इति नाटके समकालीन आधुनिक जीवनेन सह आधुनिक जीवने जे खलु जानि तथ्यानि तत्र प्रकटीकृतानि सन्ति जीवन शक्नोति। पुनश्च एकम् अन्यत् भवति सिद्धार्थचरितं नाटकं तेन विरचितं। तत्र सिद्धार्थचरित नाटके किं भवति प्रथम अंकस्य नामकरणं हंसरक्षणं, द्वितीय अंकस्य नामकरणं धर्मविचरणं, तृतीय अंकस्य संन्यासवर्णनं, चतुर्थ अंकस्य नामकरणं अभिनिष्क्रमणं,
पंचम अंकस्य नामकरणं तपश्चारणम् और अष्टम अंके पुनर्मिलनम् इति भावेन सिद्धार्थ चरितम् इति नाटकं तेन विरचितम्। मासद्वय इति समय माने मासद्वयेन एव तेन इदं तदुक्तं प्रस्तावना मुखयोः नाट्यकारेण हिंसान्मताः सम्प्रतं जाताः सर्वे मर्त्यवासिनः विज्ञान बलेन नराः चंद्रलोकं जीतवन्तः परन्तु परिमाण विकैः आग्नेयास्त्रैः वसुन्धरां थाक्य सिंहः एव शरण्यः सर्वेषाम् अधुना इदमपि स्वीकृतं तेन नाटक संरचने अवदान शतक बुद्ध माने तत्र तेन बहवः ग्रन्थाः अधीताः इति तेषां ग्रन्थेषु वा ग्रन्थस्य अध्ययने एव कुमार स्वामी कृत बुद्ध बौद्ध धर्मतर दर्शन अवनीन्द्रनाथ चित्त बंगीय नाटकादि पुस्तकानि तेन आधार ग्रंथ रूपेण स्वीकृतानि। तैः स्वयमेव तत्र प्रतिपादितं लिखितमेव तस्मिन् नाटके I have sought the depict him not as an ethereal spirit encased in a strange world, but as a normal human being endowed with a penetrating intellect and yes, possessing a heart only too full of the milk of human kindness. Buddha was the first and the best humanist in the world history, and in my humble opinion, lies the secret of his greatness as also of his claim to immortality. Siddhartha was a man of action as well as of contemplation, and this is why I have chosen the dramatic medium. मुख्यतः अस्मिन् नाटके तत्र दर्शनात्मक रीत्या सिद्धार्थस्य जीवन चरितम् आदाय यथा हंसरक्षणं नाम प्रथमे अंके प्रस्तावनायाः परं सिद्धार्थ विद्धं सुप्रिया कन्यायाः पालितं हंसशावकं संरक्षति तदर्थं देवदत्तेन सह विवादं कृत्वा औषधि प्रदानाय प्रतिष्ठते ततः प्रविष्टेन छन्दकेन सह देवदत्तस्य वाचोजुक्तिः प्रचलति अनन्तरं सुप्रिया प्रविश्य सिद्धार्थस्य प्राणिदयां प्रशंस्य हिंसाहरणाय प्रस्थिता। अन्य कथासु प्रसिद्धा दरबारे देवदत्त सिद्धार्थयोः उक्ति प्रत्युक्तिः अत्र न लभ्यते मधुरं गीतिद्वयम् अत्र योजितं वर्तते। मुख्यतः मया तत्र प्रतिपादितानि प्रायतः श्लोकान् गीतानि च मिलित्वा 275 पद्यानि केवलं सर्वत्र नाटकम् इदं सिद्धार्थस्य महिमान्वित चरित्रेण महिमान्वित भाषया एकमेव अत्र उपस्थापनेन अलमजत् विपुलाधरापि महतेन रोचते क्रियतेन तेन जदिदीन पालनम् प्रकृति व्रतस्तु सुचिराय गौतमो निखिलं तनोति सुचितस्य शासनम् निखिलं तनोति सुचितस्य शासनम्। धर्म विचरणाख्ये द्वितीय अंके अपि तथ्यं तत्र प्रतिपादितम् एवं प्रकारेण तत्र सिद्धार्थ चरितम् इति नाटकं तत्र प्रतिपादितं विद्यते। नाट्यकारयों सिद्धार्थस्य प्रसिद्ध चरित्रं स्वीकृत्य तत्र नाटकानुगुणं पात्राणि अपि संयोजितवान्। यदस्तु तत्र संक्षेपेण अत्र प्रतिपादयितुम् इच्छामि।
अत्र संगृहीतानि प्रसिद्ध कविनां वचांसि भंगी भनित्या अन्य छाया सौंदर्य विधायकानि सन्ति। यथा तत्र 24 पृष्ठायाम् उक्तं धर्मस्य तत्त्वं जन्निहितं गुहायां। पुनः अन्यत्र 23 पृष्ठायाम् अत्र लिखितं विचार मूढ़ा प्रतिभातीति मन्ये क्षुरस्य धारा निशिता दुरत्यया दुर्गपथस्तत् कवयो वदन्ति। अस्माकं तत्र आधुनिक संस्कृत साहित्यात् प्राकेव यानि शास्त्राणि आसन् तत्रापि याः उक्तयः आसन् ताः आधारीकृत्य यथा अधुनातन समाजस्य गवेषणा बा जीवन शैली अपि प्रचलति तथैव तेनैव प्रकारेण यथा जातस्य हि ध्रुव मृत्युर्ध्रुवं जन्म मृतस्य च न खलु शंका मंदायन्ते न खलु सुरुन् एवं प्रकारेण अनेकाः उक्तयः सन्ति याः खलु गवेषणात्मकेन जासां महत्त्वं जासां तात्पर्यं गवेषणात्मकेन मार्गेण विशेषतः आधुनिक संस्कृत साहित्ये ते तासाम् उक्तीनां गवेषणात्मकेन मार्गेण अत्र प्रतिपादयितुम् एवं प्रकारेण एकांकिका नाटिका अस्ति वेष्ट्रायोगः। तत्र समयः स्वल्पः आचार्य कृतिषु अन्यतमः भवति शरणार्थी संवादः। समकालीन ऐतिहासिकं विषयं विशेषतः संवादः तत्र हिस्टोरिकल स्टडी ऑफ द शरणार्थी संवादः इति भवितुम् अर्हति। यथा हिस्टोरिकल स्टडी ऑफ द ऐतिहासिकम् अध्ययनं शरणार्थी संवादस्य ऐतिहासिकम् अध्ययनम् एवं प्रकारेण तत्र गवेषणा भवितुम् अर्हति। एतद् व्यतिरिच्य अपि नाट्यकारस्य यत् तात्पर्यं कियं महत्त्वं विद्यते नाटकेषु तत् विषयान् नीत्वा अपि गवेषणाम् अस्माभिः कर्तुं शक्यते। तत्र बहवः शरणार्थिनः आगत्य अन्यस्मिन् देशे तवन्तः तेन सह अत्र नाट्यकारः ऐतिहासिक तथ्यानेन यानि चरित्राणि सन्ति तानि तेषां चरित्राणां नाम अपि तत्र प्रतिपादितं तेन इत्यपि अत्र गिरिधरी न श्रूयते समापयतु तर्हि। अधुना श्रूयते वा? श्रूयते मध्ये मध्ये श्रूयते कोऽपि शब्दः आगच्छति। मध्ये मध्ये भवतु अत्र संक्षेपेण समुपस्थापयामि। तो बहूनि तथ्यानि सन्ति। तेनैव प्रकारेण अत्र मुख्यतः शरणार्थी संवादे बांग्लादेशम् अधिकृत्य येषां शरणार्थिनां या समस्या आसीत् तासां समस्यानाम् उदाहरणरूपेण नाटकीय भङ्ग्या एव प्रतिपादितम्। एतद् व्यतिरिच्य श्रीगीतगौराङ्गम् अपि संस्कृत गीतिनाट्यं भट्टाचार्य विरचितस्य 10मं पुस्तकं भवति। एवं प्रकारेण भट्टाचार्य कल्य अस्माकं गवेषकाः आधुनिक संस्कृत साहित्यस्य जे खलु साहित्योपरि जे खलु गवेषणां कर्तुं शक्नुवन्ति तेषां कृते विद्यते जे एतेषां ग्रन्थेषु यानि तत्त्वानि सन्ति तेषां तत्त्वं लोकाभिमुखीकरणाय समाजस्य कृते एतेषां तत्त्वानां विषयम् अधिकृत्य तत्र हिस्टोरिकल स्टडी, क्रिटिकल स्टडी,
कंपेरेटिव स्टडी इति जाहा खलु शोध तान् विधिन् आकल्य एव गवेषणा भवितुम् अर्हन्ति। एवं प्रकारेण भट्टाचार्यस्य विषयस्य उपरि अहं मन्ये अत्र बहवः विषयाः सन्ति, बहूनि तथ्यानि सन्ति अत्र समुपस्थापयितुं, परन्तु समयः न विद्यते। केवलं शेषे सर्वेषां कृते मम प्रणमाञ्जलिं विनिवेद्य, विशेषतः अत्र अनुपस्थिता व्यासश्री परिवारस्य व्यासश्री व्याख्यानमालायाः ये खलु अन्वयकाः सन्ति तेषां कृते अपि कार्तज्ञं विनिवेद्य अत्र ये खलु सन्ति तेषां समेषां कृते मम प्रणमाञ्जलिं विनिवेद्य मम अत्र उपस्थापनं समापयामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। भूरिशः धन्यवादाः पण्डा महोदयाः। भवन्तः बहु सम्यक् प्रतिपादितवन्तः, परन्तु माने काचित् त्रुटि तत्र नेट्वर्क् मध्ये अभवत्। सम्यक्तया वयं न श्रुतवन्तः, परन्तु भवतां प्रयासः बहु सम्यक् आसीत्। यथा भवन्तः उक्तवन्तः, मध्ययुगे तत्र वङ्गीयानां कवीनां, वङ्गीयानां पण्डितानां संस्कृतं प्रति यत् योगदानं वर्तते तत्तु अविस्मरणीयं। वयं जानीमः गङ्गेशोपाध्यायः जस्तु नव्य न्यायस्य प्रवर्तकः, जस्तु भगवन्तं श्री जगन्नाथमपि चैलेंज कृतवान्। तत्र च उक्तवान्, ऐश्वर्य मदमत्तोषि न जानासि मदागमम्, तत्र पुनर्बौद्धे समायाते शरणं मां गमिष्यसि। एवं प्रकारेण जेषां विद्वत्ता, जेषां मनीषा आसीत् ते भवन्ति वङ्गीय कवयः, वङ्गीय विद्वांसः। वयं तत्र नारायणदास महोदयानां संस्कृतसाहित्यं प्रति वङ्गीयानाम् अवदानम् इति पुस्तकात् बहु तथ्यं ज्ञातुं पारयामः। तत्र बहवः वङ्गीयाः कवयः सन्ति, पण्डिताः सन्ति, विद्वांसः सन्ति, नाट्यकाराः सन्ति, येषाम् अवदानं संस्कृतं प्रति अविस्मरणीयं। तेषु अयं तत्र आचार्यः वीरेन्द्रभट्टाचार्यः आसीत्। तेषां विषये भवन्तः बहु सम्यक् उक्तवन्तः। तत्र वीरेन्द्रभट्टाचार्यः भारतीय प्रशासन व्यवस्थायाम् अपि कार्यं कृतवान्। तत्र प्रशासनिक सेवायामपि अयं नियुक्तः आसीत्। येषां वैशिष्ट्यम् आसीत् सनेट् संग्रह इति। सनेट् तु साधारणतः आङ्ग्लभाषाया ये कवितां रचयन्ति तत्र सनेट्, तत्र दशात्मकं पङ्क्तिविशिष्टं पद्यं भवति, परन्तु संस्कृतसाहित्ये तत्र सनेट् इति प्रथायाः प्रचलं नासीत्। परन्तु एते कवयः अर्थात् वीरेन्द्र भट्टाचार्य महोदय संस्कृतसाहित्ये सनेट् प्रथायाः, सनेट् शैल्याः संयोजनं कृत्वा तत्र कथं कवितां रचितवन्तः तत्र भवन्तः सम्यक् उदाहरणेन अत्र प्रतिपादितवन्तः। पुनश्च टीका येषाम् अन्यतमा कृतिषु अन्यतमा वर्तते। पुनश्च शार्दूलशकटम् अस्मिन् विषये भवन्तः बहु सम्यक् आलोचितवन्तः। तत्र पश्चिमबङ्गे परिवहन संस्था या वर्तते तत्र का दुर्दशा, तत्र कथं जनाः तत्र कष्टम् अनुभवन्ति, यात्रा समये कथं ते दुःखम् अनुभवन्ति, अस्मिन् विषये ते अत्र आलोचितवन्तः। पुनश्च तत्र कवि कालिदासम् अस्य भवति नाटकं, सप्ताङ्क विशिष्टं नाटकं वर्तते। पुनश्च तत्र सिद्धार्थचरितं नाटकम् अस्ति आचार्य महोदयानाम्। अस्मिन् विषये भवन्तः सम्यक् रूपेण आलोचितवन्तः। अत्र यदि अस्माकं शोधछात्राः ये सन्ति ते यदि गवेषणं कर्तुम् इच्छन्ति तर्हि तत्र येषां काव्यानां तत्र अलङ्कारविमर्शः, छन्दोविमर्शः अथवा तत्र मनोविज्ञानं कथम् एतेषां महोदयानां नाटकेषु मनोविज्ञानस्य प्रभावः वर्तते, अस्मिन् विषये अपि छात्राः गवेषणं कर्तुं प्रभवेयुः। परन्तु भवन्तः बहु सम्यक् उक्तवन्तः, भवता महान् प्रयासः विहितः, परन्तु तत्र यान्त्रिकत्रुटिः भवतु अथवा नेट्वर्कस्य त्रुटिः भवतु, तत्र सम्यक्तया न श्रुतवन्तः इति हेतोः अत्र भवतः किमपि करणीयं नास्ति। अस्तु भवतु, पुनः वयं यदा रेकर्डिङ्ग् शृण्मः तदा वयं ज्ञातुं सम्यक् कथम् आसीत् इति। अस्तु, अत्र ये सर्वे
पंडिताः ये सर्वे विद्वांसः अतः संयोजिताः सन्ति येषाम् उपस्थितिः अस्य कार्यक्रमस्य सार्थक्यं प्रतिपादयति तेषु भवन्ति अस्माकं सुनेली देई महोदयाः, गतिकृष्ण पाणिग्राही महोदयाः, अत्र मम शोधछात्रः वर्तते हरिदास सूत्रधार मानसीमाल महोदयाः, तत्र केरलतः संयोजिताः सन्ति नारायण नम्बोदरी महोदयाः, आसामतः रुणिमा शर्मा महोदयाः, तत्र अस्माकं कार्यक्रमस्य ये निदेशकाः भवन्ति उमाकान्त पण्डा महोदयाः अपि संयोजिताः सन्ति। पुनश्च दिल्लीतः कुलदीप कुमार अपि संयोजिताः आसन्। अस्माकं ये समन्वयकाः प्रोफेसर षडङ्गी महोदयाः अपि मध्ये अत्र संयोजिताः अभवन्। पुनश्च धर्मानंद राउत महोदयाः श्री लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालयतः अपि ते संयोजिताः आसन्। अत्र ये सर्वे शोधछात्राः गवेषकाः मार्गदर्शकाः अत्र उपस्थिताः सन्ति तेषां समेषां व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। पुनश्च अत्र विशेषतः अस्माकं ये गुरुपादाः आचार्याः हरकृष्ण सत्पथी महोदयाः बहु समयं व्ययीकृत्य अस्मान् कृते प्रबोधितवन्तः तेषामपि व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। पुनश्च इदानीम् अस्माकं निदेशका महोदयाः सन्ति उमाकान्त पण्डा महोदयाः, ते शान्तिपाठं करिष्यन्ति। उमाकान्त पण्डा महोदयः। हरि ओम श्री गुरुभ्यो नमः। वेदाहमेतं पुरुषं महन्तं आदित्यवर्णं तमसा पुरस्तात् तुमे कविरित्वा मृत्युमाम् इति नान्या पन्था विद्यते अयनाय। ओम देहो शांति अंतरिक्षम शांति पृथ्वी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्मा शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। धन्यवादाः पण्डा महोदयाः। तर्हि इदानीं वयं सर्वे अन्म्यूट् कुर्मः, विश्वशान्ति प्रार्थनाय तत्र प्रार्थनां कुर्मः। सर्वे सर्वे भवन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। इदानीम् अस्माकं समन्वयकाः संयोजिताः सन्ति। जयतु।